वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्न कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेभ्यो नमो नमः। मम नाम चिन्मयानंद पंडा। अहम केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री रणवीर परिसर शिक्षाशास्त्री विद्याशाखायाः प्रथम सनातस्य छात्रः अस्मि। मम अनुक्रमांक 15। मम मार्गदर्शक शिवाशिष महोदयः। अद्य मम विषय अस्ति प्रथम सन्नाधे तृतीयपत्रं शिक्षणाधिगमयोः शैक्ष्य प्रविधि। अद्य तृतीयपत्रं विषय चतुर्थ यूनिट मध्ये चतुर्थ अन्विति मध्ये स्थित्वा दलशिक्षणस्य विषये किञ्चित् अहं वदामि। दलशिक्षण इत्युक्ते टीम लर्निंग। टीम लर्निंग इत्युक्ते कश्चित् समूहानां नीत्वा एकः छात्रसमूहानां प्रति तान् अवबोधनाय, तान् अधिगमनाय, तान् पठनाय, तान् सर्वांगीण विकासाय निमित्तं तस्य कार्यं भवति। दलशिक्षणम् इत्यत्र कार्यं भविष्यति। दलशिक्षणं प्रायतः केचन छात्राणां नीत्वा तान् तस्य अवबोधनस्तरं, तस्य ज्ञानस्तरं, तस्य मूल्यांकनं, तस्य व्यवस्था केन प्रकारेण कस्मिन् प्रकारेण छात्रस्य अधिगमनं भविष्यति तत् विषये सम्पूर्णतया विश्लेषणात्मकं कृत्वा छात्रं पाठयति। तन्मध्ये दलशिक्षणमध्ये एकः शिक्षकस्य न भविष्यति। शिक्षकाणां समाहारेण समूहानां छात्राणां समूहं प्रति शिक्षं प्रेरयति। दलशिक्षणं भविष्यति। दलशिक्षणस्य प्रमुखा आवश्यकता अस्ति कस्मिन् शिक्षकाणां मिलित्वा एकस्य छात्रसमूहानां अभिवर्धनाय, ज्ञानस्य अभिवर्धनाय, अधिगमनाय कार्यं भविष्यति। पुरातनकाले अथवा वर्तमानकाले शिक्षकानां कार्यम् अतीव कार्यं भविष्यति। अस्मिन् कारणात् शिक्षकः पुनः वर्षात् पर्यन्तम् एकः विषयस्य पाठयति। परन्तु एकः विषयस्य पठनाय तस्य बोरिंग भविष्यति। तत्र तस्य मनसि पीडा आगच्छति। तान् निमित्ताय शिक्षकाणां निमित्तस्य एषः दलशिक्षणम् अतीव गुरुत्वपूर्ण आसीत्। दलशिक्षणम् एकः विषयस्य शिक्षकस्य शिक्षयति, तत् विषये पठयति, तत् विषये पाठयति। परन्तु अत्र अनेक विषय विशेषज्ञ अत्र आगत्वा तस्य विषये चर्चां करोति। अस्मिन् दलशिक्षणस्य प्रथमः सोपानः अस्ति योजना, प्लानिंग। प्रथमतः कस्मिन् छात्रस्य उद्बोधनार्थम् एकः योजना भविष्यति। कस्मिन् कार्यक्रमस्य सञ्चालनार्थम् एकः योजना प्रस्तुतं भवति। तत् परतः कार्यतः साफल्यं भविष्यति। एवं प्रकारेण तस्य कार्यस्य सफलनिमित्तं प्रथमतः दलशिक्षणस्य योजना भविष्यति। कः शिक्षकः कस्यां प्रति शिक्षां प्रेरयति तत् विषये योजनाबद्ध भविष्यति। तत्परः च ऑर्गनाइजेशन व्यवस्था भविष्यति। व्यवस्था केन प्रकारेण शिक्षार्थी तस्य ज्ञानम् वर्धनं भविष्यति, अधिक कुशलता भविष्यति, तत् निमित्ताय अस्य वर्णनं भविष्यति। व्यवस्थां सम्पूर्णरूपेण आवश्यकता आसीत्। तत्परतः आगच्छति प्रथमतः योजना भविष्यति, द्वितीयतः ऑर्गनाइजेशन भविष्यति, तृतीयतः भवति इवोल्यूशन ऑफ द रिजल्ट, परिणामस्य मूल्यांकनं। दलशिक्षणस्य मूल्यांकननिमित्तं छात्रसमूहानां नीत्वा तान् कस्मात् पर्यन्तं तस्य अवबोधनं भविष्यति, तान् प्रति गत्वा शिक्षार्थीनां पाठयति।